पुनर्मूषको भव। एकस्मिन् वने एकः आश्रमः आसीत्। तत्र एकः मुनिः अवसत्। सः मुनिः योगविद्यायाम् अतिनिपुणः आसीत्। एकदा एकः मूषकः योगसिद्धे क्रोडं प्राविशत्। मुनिः अपश्यत् यत् बिडालः तं खादितुम् आगच्छति। सः मूषकम् अवदत्, त्वम् अपि बिडालः भव। मुनेः योगबलेन मूषकः तत्क्षणं बिडालः अभवत्। एकस्मिन् दिने बिडालः धावित्वा मुनेः समीपम् आगच्छत्। मुनिः अपश्यत् यत् कश्चित् कुक्कुरः बिडालं हन्तुम् आगच्छति। मुनिः अकथयत्, त्वमपि कुक्कुरः भव। बिडालः तत्क्षणम् एकः कुक्कुरः अभवत्। सः कुक्कुरः निर्भयम् इतस्ततः भ्रमति। एकदा सः कुक्कुरः सिंहात् भीतः मुनेः शरणम् आगच्छत्। मुनिः अवदत्, त्वम् अपि सिंहः भव। मुनेः कृपया सः कुक्कुरः सिंहः अभवत्। तं सिंहः दृष्ट्वा सर्वे मुनयः कथयन्ति स्म, धन्य एषः योगसिद्धिः, यस्य कृपया मूषकः सिंहः अभवत्। एतदुक्त्वा सिंहः अचिन्तयत्, यावद् अयं मुनिः जीवति तावद् मम स्वरूपस्य अपकीर्तिः भविष्यति। अतः अहं मुनिं मारयित्वा निश्चितः भवामि। एतत् चिन्तयित्वा सः सिंहः मुनिं मारयितुम् आगच्छत्। मुनिः तस्य दुर्भावं ज्ञात्वा अशपत्, मूढ, त्वं कृतघ्नः असि, अतः त्वं पुनः मूषकः भव। मुनेः वचनानन्तरं सिंहः पुनः मूषकः अभवत्। नमो नमः।